अस्माकं स्वर्गस्थः पितः तव नाम पवित्रं पूज्यताम् तव राज्यम् आयातु यथा स्वर्गे तथा मेदिन्याम् अपि तव इच्छा सिद्ध्यतु शिवस्तनं भक्ष्यम् अद्य असम्भ्यं देहि वयं च यथा अस्मत् अपराधिनं क्षमामहे तथा त्वम् अस्माकम् अपराधान् क्षमस्व अस्मांश च परीक्षं मा वय अपि तु दूरामात् उद्धार यतो राज्यं पराक्रमः प्रतापशकः यगे यगे तवैव एमेन। सर्वे जना नमो नमः। सुरक्षा सुबोध विश्व मनोज्ञ ललित हृदय रमणीय अमृतवाणी संस्कृत वश नव्य कृष्ट नच कठिना नव्य कृष्ट नच कठिना सर्वे जनाः मन संस्कृत दिवस्यः शुभकामनाएं। धन्यवाद। Good morning, children. It was a pleasant surprise when your teachers came in and said you have to talk something in Sanskrit. But you don't evaluate me now. You have to give me full marks because I am your director. So I'm sure you will give me full marks. Anyway, I'm wishing you and the Sanskrit department and especially your teachers for the good work they are doing. And you and your parents are happy with them because I get good report about you, the way they are teaching. So the Sanskrit department is awesome and you continue your hard work, continue to learn new technology because that is the trend of the year. So wishing you all a happy Sanskrit Divas. सुप्रभातम भाषासु मुख्य मधुर दिव्य गिर्वाण भारती तत्रापि काव्यं मधुरं तस्मादपि सुभाषितं सर्वेषां मम हार्दः संस्कृत दिवसस्य शुभाशयः धन्यवाद। Good morning boys and girls and my dear teachers. Today, as we observe the Sanskrit Day, I would like to tell you the meaning of Sanskrit. The term Sanskrit is derived from the conjoining of the prefix sam meaning samaya, which indicates entirely, and krit means perfectly done. In terms of communication, reading and the use of vocabulary to express one's emotion. Today, it is still widely used in reading of sacred texts and hymns. It was termed as Devavani, which means God's language generated by the god Brahma. Sanskrit has had a major impact on other Indian languages such as Hindi, which is presently the official language, and Indo-Aryan languages such as Kannada and Malayalam. I wish you all the very best, children, as you take part in all the activities conducted in Sanskrit. May God bless you. Thank you. भावानाम् आविष्करणं भाषा इति भाषायाः सरललक्षणम् अस्ति। अस्माकं भारतदेशे उद्भूताः प्रायः सर्वाः भाव आविष्करणं सम्यक् प्रकटयन्ति। इति भाषा भारतस्य प्राचीनतम भाषा अस्ति। सर्वेभ्यः नमो नमः। मम नाम श्रेयसः। अद्य अस्माकं टिम्पनी विद्यालये संस्कृतकार्यक्रमम् आयोजिताः भवन्ति। अस्माकं विद्यालयस्य छात्राः विविध नृत्य गान श्लोक संभाषण आदि रूपेण कार्यक्रमं भवतां पुरतः प्रदर्शितुम् उद्भूताः भवन्ति। आगच्छन्तु कार्यक्रमम् आरम्भं कुर्मः। जयतु भारतं, जयतु संस्कृतं। धन्यवादः।
मृत्तिका अस्ति। वन्दना। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुश्च सखा त्वमेव, त्वमेव विद्या द्रविणं त्वमेव, त्वमेव सर्वं मम देवदेव। धन्यवाद। सर्वेभ्यः नमो नमः। मम नाम ऐरन्। अहं पञ्चमी कक्षायां पठामि। मम विद्यालयः नाम टिम्फनी विद्यालयः। श्लोकम्। अन्नदानं परं दानं विद्यादानमतः परम्। अन्नेन क्षणिका तृप्ति यावज्जीवन् च विद्यया। This sloka is a comparison between food and knowledge. Food that we eat only lasts for few moments until we are hungry again. But the knowledge and the skill that we acquire takes the responsibility of taking care of us the entire life. Dhanyavadaham. सर्वेभ्यः नमो नमः। मम नाम अनुरागः। अहं टिम्पनी विद्यालये पञ्चमी कक्षायां पठामि। अद्य अहं संस्कृतश्लोकां वदिष्यामि। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। विद्वत्त्वं च नृपत्वं च नैव तुल्यं कदाचन। स्वदेशे पूज्यते राजा विद्वान् सर्वत्र पूज्यते। मनसा चिन्तितं कर्म वचसा न प्रकाशयेत्। अन्यलक्षितकार्यस्य यतः सिद्धिः न जायते। भूमेः गरीयसी माता स्वर्गात् उच्चतर पिता। जननी जन्मभूमिश्च स्वर्गादपि गरीयसी। धन्यवादाः। नमस्कारः। मम नाम वैष्णवी। अहं सप्तमकक्षायां C मध्ये पठामि। तेजोमयानन्दस्वामिनः विरचित जन्मदिनशुभाशयः अत्र अहं संस्कृते वदामि। जन्मदिनमिदम् अय प्रिया सखे। जन्मदिनमिदम् अय प्रिया सखे। शन्तनोतु ते सर्वदा मुदम्। शन्तनोतु ते सर्वदा मुदम्। जन्मदिनमिदम्
means. Oh dear friend, may this birthday bring a freshness, a joy to you forever. Indeed, we all pray for your long life. May the Lord always protect you. With noble deeds, may you attain fame and may your life be fulfilled. Dhanyavadah. भवतु भारतं शक्तियुक्ति संवृतं भवतु भारतं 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 भवतु भारतम् शस्त्रधारकं शास्त्रधारकं शस्त्रधारकं शास्त्रधारकं शस्त्रशास्त्रधारकं भवतु भारतं शस्त्रशास्त्रधारकं भवतु भारतम् भारतं भारतं भवतु भारतम् भवतु भारतं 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 भवतु भारतम् कर्मनैष्ठिकं धर्मनैष्ठिकं कर्मनैष्ठिकं धर्मनैष्ठिकं कर्म धर्मनैष्ठिकं भवतु भारतं कर्म धर्मनैष्ठिकं भवतु भारतं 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 भवतु भारतम् साधकं मुक्तिसाधकं भक्तिसाधकं मुक्तिसाधकं भक्तिमुक्तिसाधकं भवतु भारतं भक्तिमुक्तिसाधकं भवतु भारतं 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 भवतु भारतं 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 भवतु भारतम् Hello everyone, I am N. Shri Ashrita of class 6E. Today I will be reciting a shloka from Subhashitani. The shloka goes like this. Swagrihe pujyate murkhah, swagrame pujyate prabhuhu, swadeshe pujyate raja, vidvan sarvatra pujyate. The shloka means an unwise man is important only in his home. A lord or leader is respected only in his village. A king is worshipped in his country, whereas a learned man is honored everywhere. Thank you. नमो नमः। मम नाम कलिका। अहं छठः कक्षायां पठामि। अहं टिम्पनी विद्यालये पठामि। अहं विशाखानगरे वसामि। अद्यहम् एका श्लोका वदामि। भूमे गर्यसि माता, स्वर्गात् उच्चतरः पिता, जननी जन्मभूमिश्च स्वर्गात् अपि गर्यसि। इसका अर्थ है भूमि से श्रेष्ठ माता है, स्वर्ग से ऊंचे पिता है। माता और मातृभूमि
स्वर्ग से भी श्रेष्ठ है। धन्यवादः। सर्वेभ्यः नमो नमः। मम नाम वंचिका अस्ति। अहं षष्ठं कक्षायां पठामि। मम विद्यालयस्य नाम टिम्पनी विद्यालय अस्ति। अहम् एकं श्लोकं पठति। सर्वे भवन्तु सुखिनो, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग्। सर्वे भवन्तु सुखिनो, may all living beings stay at peace. सर्वे सन्तु निरामया, may no one suffer from illness. सर्वे भद्राणि पश्यन्तु, may everyone see what is auspicious. मा कश्चित् दुर्भाग्ये, may no one suffer. धन्यवादः। सर्वेभ्यः नमो नमः। मम नाम अक्षया अस्ति। अहं षष्ठकक्षायां पठामि। मम विद्यालयस्य नाम टिम्पनी विद्यालयः अस्ति। अद्य अहम् एकां कथां वदतु। कथायाः नाम चतुरः काकः। एकः काकः अस्ति। काकस्य पिपासा अस्ति। तदा ग्रीष्मकालः। काकः अत्र पश्यति, जलं नास्ति। तत्र पश्यति, जलं नास्ति। सर्वत्र पश्यति, जलं नास्ति। काकः कष्टेन वनं गच्छति। तत्र सः एकं घटं पश्यति। काकः अतीव सन्तोषः भवति। घटे किञ्चित् जलमस्ति। काकः चिन्तयति, कथमहं जलं पिबामि। काकः एकम् उपायं करोति। काकः शिलाखण्डं स्वीकरोति, घटे स्थापयति, जलम् उपरि आगच्छति। काकः पुनः पुनः शिलाखण्डं स्वीकरोति, घटे स्थापयति, जलम् उपरि आगच्छति। काकः सन्तोषेण जलं पिबति। काकः सन्तोषः गच्छति। धन्यवाद। सुप्रभातम्। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतं मातरम्। सर्वानां जनानां संस्कृतदिनस्य शुभशः। धन्यवादः। नमस्कार, मम नाम दायशा। अद्य संस्कृतस्य शिष्टाचारः पठामि। हेलो मास्तु, हरि ओम् अस्तु, नमस्ते नमस्ते मास्तु, नमस्कारः अस्तु, गुड मॉर्निंग मास्तु, सुप्रभातमः अस्तु, गुड नाइट मास्तु, शुभरात्रिः अस्तु, प्लीज मास्तु, कृपयाः अस्तु, एक्सक्यूज मी मास्तु, क्षम्यतामः अस्तु, Congratulations मास्तु, अभिनन्दनानि अस्तु, see you again मास्तु, पुनः मिलामः अस्तु, वेलकम मास्तु, स्वागतम् अस्तु, थैंक्स मास्तु, धन्यवादः अस्तु, पुनः मिलामः, धन्यवाद। सर्वेभ्यः नमो नमः। मम नाम अनुरागः। अहं पञ्चमी कक्षायां पठामि। मम विद्यालयस्य नाम टिम्पनी विद्यालयः अस्ति। अहं विशाखानगरे वसामि। अद्य अहं वैज्ञानिकः अस्मि।
धन्यवादाः। सर्वेभ्यः नमो नमः। मम नाम आयुर्। अद्य अहं फैंसी ड्रेस कार्यक्रमे एक महिलावेश धारणं करोमि। महिला एक गृहिणी अस्ति। महिला एक जननी अस्ति। महिला एक शिक्षिका अस्ति। महिला एक वैद्य अस्ति। अतः महिला एक सर्वश्रेष्ठ अस्ति। धन्यवादः। Hello everyone, I am Parth Patil of class 8C and today I am going to tell you some Sanskrit shlokas that have a great meaning. So come on, let's get started. Okay, the first shloka which I am going to tell you is Udyamena hi siddhyanti karyani na manorathayah na hi suptasya simhasya pravishanti mukhe mrugaah. The meaning of this shloka is entrepreneurship, that is, work gets accomplished only by hard work, not just by wishing. Just like a deer does not enter the mouth of a sleeping lion, but the lion itself has to make an effort. The second shloka goes as follows. Vani rasvati yasya yasya shamvati kriya lakshmihi danavati yasya safalam tasya jivatam. The meaning of this shloka is a man whose speech is sweet, whose work is laborious, whose wealth is used for charity, his life is successful. Third shloka which I am going to tell you is Pradoshe Deepakah Chandrah Prabhate Deepakah Ravihi Trailokya Deepakah Dharmah Suputrah Kula Deepakah. The meaning of this shloka is the moon is a lamp in the evening, the sun is the lamp in the morning, the dharma is the lamp in the three worlds, and the sun is the lamp of its own kind. The fourth shloka is Priya Vakya Pradane Sarve Tushyanti Jantavah Tasmat Tadev Vakyavyam Vachane Kadaritu. The meaning of this shloka is all living beings are satisfied by speaking dear sentences, so only dear words should be spoken. How are you miserly in speaking such words then? The fifth and the final shloka goes as follows. Sevit vyo mahavrukshah phalam cha chhaya samanvitah yadi devad phalam nasti chhaya kena nivaryate. The meaning of this shloka is one should serve a huge tree because it is full of fruit and shade. If unfortunately there are no fruits, then who can stop the shadow? Thank you everyone. This was Parth Patil of class 8C with my 5 Sanskrit shlokas with deep meaning. Thank you. Sanskrit shlokas on importance of education. Vidya dadati vinayam, vinayad yati patratam, patratvat dhanam apnoti, dhanat dharmam tatah sukham. This means that knowledge gives us discipline, discipline comes from worthiness, worthiness gives us wealth, and with wealth one can do good deeds. And the combination of all these things gives us immense joy and pleasure. Alasasya kuto vidya, avidhasya kuto dhanam, adhanasya kuto mitram, amitrasya kuto sukham. This means that if no effort, no knowledge, then no money, then no friends, then no joy. Nasti vidya samam chakshu, nasti satya samam tapah, nasti rag samam dukham, nasti tyag samam sukham. This means that knowledge is the greatest I, truth is the highest penance, attachment is the biggest pain, and renunciation is the highest happiness. Thank you. नमस्कारः, मम नाम हविषा। अति अहं वन्दे मातरं
गीतं गायामि। वन्दे मातरम् सुजलां सुफलां मलयज शीतलां सस्यश्यामलां मातरं वन्दे मातरम् वन्दे मातरम् शुभ्रज्योत्स्ना पुलकितयामिनी फुल्लकुसुमिता द्रुमदलशोभिनी सुहासिनी सुमधुरभाषिणी सुखदां वरदां मातरं वन्दे मातरं वन्दे मातरं वन्दे मातरं। जय हिंद। मम देशो भारतं मम भाषा संस्कृतं मम देशो भारतं मम भाषा संस्कृतं जन्मभूमिरस्माकं भारतं जन्मभूमिरस्माकं भारतं जननीयं वाङ्मयस्य संस्कृतम् अनाद्यनन्त विश्वविहित शौर्यधैर्यकीर्तिसहितं भारतीयः वयम्। Very good morning to one and all, and on this auspicious occasion of Virtual Sanskrit Day 2021, I would like to say a few words. Every year Sanskrit Day is celebrated in the month of August. Sanskrit is the mother of all Indian languages. This year the day is more special as it was given the priority in the recently announced new national educational policy by our Honorable Prime Minister Narendra Modi. Sanskrit is one of the most precious gifts given by India to the entire world. In its name itself, there is culture, sophistication, and purity. It gives the universal philosophy of Vasudeva Kutumbakam. The Sanskrit language is believed to be originated in India around 3500 years ago. It is also known as Devavani, the God's language. The first Sanskrit Day was celebrated in the year 1969. Many languages find its root in Sanskrit, including Hindi, Gujarati, Bengali, and so on.
Sanskrit in its original form is Samskrut, which literally means well prepared or polished language. It attributes the rich culture of India. Sudharma is the only daily newspaper in the world in Sanskrit language. It has been published from 1970 in Mysore and Karnataka. The grammar of Sanskrit was composed thousands of years ago before the Christ, while English grammar started taking its initial form in 1600 AD, about 2000 years after the Sanskrit grammar. No doubt, the aura of Sanskrit will shine even more brilliantly in the days to come. Thank you. सुप्रभातं, मम नाम नफीसा अस्ति। अहं सप्तकं कक्षायां पठामि। अहं सूक्तिमुक्ता वदामि। विद्या विन्दते अमृतं। Learning bestows the nectar of life. Shilam param bhushanam. Character is the greatest ornament. Dirgha sutri vinshayati. One who procrastinates is doomed. Dhanyavadam. सर्वेभ्यः नमो नमः। सर्वे जनाः मम हार्दिकान् संस्कृत दिवसस्य शुभकामनाः। जयतु संस्कृतं, जयतु भारतम्। धन्यवादः। नमः सर्वेभ्यः। मम नाम सहस्रा अस्ति। मम सप्तमकक्षायां पठामि। मम विद्यालयस्य नाम टेम्पनी विद्यालयः अस्ति। अद्य अहम् एका कथा वदामि। एकः शृगालः वनं गच्छति। एकः शृगालः वनं गच्छति। पिपासा तस्य पिपासया बुभुक्षया वनं गच्छति। सः वनं गच्छति। तत्र गच्छति किमपि न लभते। तत्र गच्छति किमपि न लभते। इतोपि गच्छति किमपि न लभते। इतोपि गच्छति किमपि न लभते। श्रानः जायते किनः जायते। तस्य श्रानः जायते किनः जायते। किञ्च करोति सः किञ्च करोति। किञ्च करोति सः किञ्च करोति। वामतः पश्यति। दक्षिणतः पश्यति। अग्रतः पश्यति। पृष्ठतः पश्यति। वामतः पश्यति। दक्षिणतः पश्यति। अग्रतः पश्यति। पृष्ठतः पश्यति। स्वेदः जायते तृषा जायते। सः स्वेदः जायते तृषा जायते। किञ्च पश्यति सः किञ्च पश्यति। किञ्च पश्यति सः किञ्च पश्यति। सः पश्यति द्राक्षालतां। सः पश्यति द्राक्षाफलम्। सः पश्यति द्राक्षालतां। सः पश्यति द्राक्षाफलम्। उपरि उपरि लतासु दृश्यते च तत्फलम्। उपरि उपरि लतासु दृश्यते च तत्फलम्। अनुक्षणं तन्मुखे रसः जायते। अनुक्षणं तन्मुखे रसः जायते। किञ्च करोति सः किञ्च करोति। किञ्च करोति सः किञ्च करोति। एकवारम् उत्पतति। द्विवारम् उत्पतति। त्रिवारम् उत्पतति। पुनः पुनः उत्पतति। एकवारम् उत्पतति। द्विवारम् उत्पतति। त्रिवारम् उत्पतति। पुनः पुनः उत्पतति। स्वेदः जायते श्रमः जायते। तस्य स्वेदः जायते श्रमः जायते। किं कथयति सः किं कथयति। सुभाषितम्। चयमनस्य कुर्वन्ति तिष्ठन्ति स्वयमातपे। फलानयपि पराताय वृक्षः सत्पुरुषा इव. The meaning of this is trees stand in the sun and give shade to others. Their fruits are also for others. Likewise, good people bear all hardships and give welfare to others.
They give others whatever they have earned. Dhanyavadah. नमस्ते सर्वेषां संस्कृत दिवस्य शुभाशयाः। अस्माकं विद्यालयस्य निर्देशिका श्रीमती नलिनी नेल्सन महोदया च प्रधानाचार्या श्रीमती क्रिस्टबल स्टीवन्सन महोदया द्वौ अपि संस्कृतस्य कृते अधिकम् आदरं प्रकटयन्ति। तेभ्यः मम हार्दिक धन्यवादनं निवेदयामि। विद्यालयस्य संयोजिकाः श्रीमती सुधा पट्नायक महोदया च श्रीमती जीनत महोदया अपि मम हार्दिक धन्यवादनं समर्पयामि। अस्मिन् अवसरे संस्कृत छात्राः च सर्वे उत्तमरीत्याः कार्यक्रमान् दत्तवन्तः। तेभ्यः सर्वे मम हार्दिक धन्यवादनं समर्पयामि। वदतु संस्कृतं, जयतु संस्कृतं। धन्यवादाः।